अथ सप्तमोऽध्यायः अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु ज्ञानं तेहं स विज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वानेह भूयोन्यत् ज्ञातव्यमवशिष्यते। ॐ श्री परमात्मने नमः। अथ सप्तमोऽध्यायः। श्रीभगवानुवाच मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेहं स विज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वानेह भूयोन्यत् ज्ञातव्यमवशिष्यते।